सर्वेभ्यः नमो नमः सुस्सायं च। अद्य आदौ वैदिकछन्दसां परिचयं कुर्मः। वैदिकछन्दांसि अक्षरप्रधानानि भवन्ति। अत्र अक्षराणामेव न तु मात्राणां गणना क्रियते। गायत्रीछन्दसि 24 अक्षराणि सन्ति। उष्णिक्छन्दसि 28 अक्षराणि सन्ति। अनुष्टुप्छन्दसि 32 अक्षराणि सन्ति। बृहतीछन्दसि 36 अक्षराणि सन्ति। पङ्क्तिछन्दसि 40 अक्षराणि सन्ति। त्रिष्टुप्छन्दसि 44 अक्षराणि सन्ति। जगतीछन्दसि 48 अक्षराणि सन्ति। एवं संक्षिप्तरूपेण वदामश्चेत् गायत्रीछन्दसः एकस्मिन् पादे 6 अक्षराणि सन्ति। उष्णिक्छन्दसः एकस्मिन् पादे 7 अक्षराणि सन्ति। अनुष्टुप्छन्दसः एकस्मिन् पादे 8 अक्षराणि सन्ति। बृहतीछन्दसः एकस्मिन् पादे 9 अक्षराणि सन्ति। पङ्क्तिछन्दसः एकस्मिन् पादे 10 अक्षराणि सन्ति। त्रिष्टुप्छन्दसः एकस्मिन् पादे 11 अक्षराणि सन्ति। जगतीछन्दसः एकस्मिन् पादे 12 अक्षराणि सन्ति। एवं वैदिकछन्दसः। वैदिकछन्दांसि पठित्वा इदानीं निरुक्ते प्रोक्त षड्भावविकारान् पठामः। भवतीति भावः, तद्विकाराः एव भावविकाराः। ते च भावविकाराः जायते, अस्ति, विपरिणमते, पुनः वर्धते, अपक्षीयते, विनश्यतीति षड्विधाः भवन्ति। जायते इत्ययं शब्दः पूर्वभावस्य आदिमाचष्टे नापरभवम् आचष्टे नापि अस्तित्वस्य प्रतिषेधं करोति। यतोहि अस्तित्वं प्रतिषेधयन् अनात्मकः एव स्यात्। कम् आलम्ब्य जायेत। अस्ति इत्येष शब्दः च उत्पन्नस्य सत्त्वस्य अवधारणं तन्मात्रं ब्रवीति, न तु विपरिणामम् आचष्टे अपूर्णत्वात्। न तं प्रतिषेधयति उपस्थितत्वात्। विपरिणमते इति एषः शब्दः अपच्यमानस्य तत्त्वात् अभ्रश्यमानस्य विकारं विक्रियामात्रं ब्रवीति। न वृद्धेः अर्थमाचष्टे अपूर्णत्वात् न च तां प्रतिषेधति उपस्थितत्वात्। वर्धते इत्येष शब्दः स्वेषाम् अङ्गानां शिरोग्रीव बाहु उदरादीनाम् अभ्युच्चयं ब्रवीति, अथवा हिरण्यधान्यादीनाम् अभ्युच्चयं ब्रवीति। यथा वर्धते विजयेन इति वा वर्धते शरीरेण इति वा। अत्र वर्धते इति ब्रुवाणो न अपक्षयम् आचष्टे नापि तं प्रतिषेधयति। अपक्षीयते तु तथा एव यथा स्वाङ्गैः
साम्योगिकैः वा द्रव्यैः उपचीयते इत्येवम् उपचयप्रयोगः पूर्वनिर्दिष्टः सः अपक्षीयते इत्यनेनैव विपरीतं व्याख्यातः। वृद्धेः प्रातिलोम्यं तु अपक्षयः एव भवति। तत्रापि न आचष्टे अपरभावं न वा प्रतिषेधति। विनश्यति इत्येषः शब्दः अपरभावस्य आदिमाचष्टे न पूर्वभावम् आचष्टे तस्यां च अवस्थायां विद्यमानम् अपि पूर्वभावम् अपक्षीयते अर्थं न आचष्टे न प्रतिषेधति। अतः अन्ये सर्वे भावविकाराः एतेषामेव विकाराः भवन्ति इति। अर्थात् भावविकार षट्कादि अन्यत्वेन ये भावविकाराः लक्ष्यन्ते न ते पृथक् सन्ति अपि तु ते सर्वे एतेषामेव विकाराः भवन्ति। अथ निरुक्तस्य अनुसारेण देवतास्वरूपनिरूपणं कुर्मः। देवतास्वरूपनिरूपणे यास्काचार्यः चतुर्णां मतानां विचाराणां वा उल्लेखं करोति। पौरुषविध्यम् अपौरुषविध्यं नित्यम् औभयविध्यं कर्मार्थात्म उभयविध्यं च। देवतानाम् आकारविषये एके आचार्याः देवानां पुरुषविधत्वं स्वीकुर्वन्ति। स्तुतीनां चेतनवताम् एव अभिधायकत्वात्। किञ्च स्तुतिप्रकरणे देवतानां बाह्वादीनाम् अङ्गानां वर्णनं कृतम् अस्ति। देवतानां बाहु आदीनाम् अङ्गानां वर्णनं कृतम् अस्ति। अत एव तेषां पुरुषविधत्वम् आयाति दृष्टिपथे यथा ऋष्वात इन्द्रस्थविरस्य बाहु इति। ऋग्वेदस्य षष्ठमण्डले इयं ऋक् वर्तते। अन्यच्च ते पौरुषविधिकैः द्रव्यसंयोगैः संस्तूयन्ते यथा आद्वाभ्यां हरिभ्याम् इन्द्र याहि कल्याणीर्जाया सुरनं गृहीते इत्यादयः। किञ्च देवाः पौरुषविधिकैः कर्मभिः संस्तूयन्ते। अत एव तेषां पौरुषविध्यं सिद्ध्यति यथा अद्धीन्द्र पिब च प्रस्थितस्य। एके आचार्याः देवतानाम् अपुरुषविधत्वं स्वीकुर्वन्ति। ते कथयन्ति यत् देवतानाम् अपुरुषाकारत्वं दृश्यते यथा अग्निर्वायुरादित्य पृथिवी चन्द्रमसां प्रत्यक्षतः अपुरुषविधत्वं दृश्यते। तत्सामान्यात् इन्द्रादयः अपि अपुरुषविधा देवतात्मा विशेषा सन्ति एव। किञ्च येन प्रकारेण चेतनवतां स्तुतयः दृश्यन्ते तेनैव प्रकारेण अचेतनवतामपि स्तुतयः दृश्यन्ते वेदेषु यथा अक्षप्रभृतीनि ओषधिपर्यन्तानि इति। अन्यच्च येन प्रकारेण देवाः
पुरुषविधिकैः अङ्गैः संस्तूयन्ते तेनैव प्रकारेण अचेतनेष्वपि स्तुतयो भवन्ति वेदेषु यथा अभिक्रन्दति हरितेभिरासभिः इति ग्रावास्तुतिः। अन्यच्च येन प्रकारेण पौरुषविधिकैः द्रव्यसंयोगैः संस्तूयन्ते तेनैव प्रकारेण अचेतनानामपि स्तुतयः भवन्ति यथा सुखं रथं युयुजे सिन्धुरश्विन् इति नदीस्तुतिः। अन्ये आचार्याः स्वीकुर्वन्ति यत् देवाः पुरुषविधाः अपुरुषविधाः च उभयात्मकाः सन्ति अपिवोभयविधा स्युः। अथवा इमे पुरुषविधाः अपि देवाः पृथिव्यादीनां कर्मात्मानः स्युः अपुरुषविधाः क्षितिजलादयः परे तु अधिष्ठातारः पुरुषविग्रहाः यथा यज्ञः अश्वमेधातिः अधिष्ठातुः यजमानस्य यथोक्तं महाभारते आख्यानम् इदम्। पृथिवी स्त्रीरूपेण भारावतरणाय ब्रह्माणं ययाचे अग्निश्च ब्राह्मणरूपेण वासुदेव अर्जुनौ उभौ खाण्डवं ययाचे पुरुषेण अग्निरूपेण च खाण्डवं ददाह। तदेतत् मन्त्रदर्शनात् देवतानां स्वरूपं चतुर्था भिद्यते पौरुषविध्यम् अपौरुषविध्यम् उभयात्मकं कर्मार्थात्म उभयविध्यं च इति। इदानीं मन्त्रभेदान् पठामः। तत्काम ऋषिः यस्यां देवतायाम् आर्धपत्यम् इच्छन् स्तुतिं प्रयुङ्क्ते तत् दैवतः समन्त्रः भवति। ते मन्त्राः त्रिविधाः भवन्ति परोक्षकृताः प्रत्यक्षकृताः आध्यात्मिक्याः च। परोक्षकृताः मन्त्राः परोक्षकृताः ऋचः सर्वाभिः नामविभक्तिभिः युज्यन्ते आख्यातस्य प्रथमपुरुषैः च युज्यन्ते यथा इन्द्रो दिवः इन्द्र ईशे पृथिव्याः इन्द्राय सामगायत इन्द्रस्य नु वीर्याणि प्रवोचम् इन्द्रेण एते त्रित्सवो वेविषाणाः नेन्द्रात् ऋते पवते धाम किञ्चन। इमाः सर्वाः ऋचः परोक्षकृताः सन्ति। एतासां सर्वाभिः नामविभक्तिभिः संयुक्तत्वात् आख्यातस्य प्रथमपुरुषस्य युक्तत्वात् च। प्रत्यक्षकृताः मन्त्राः ये मन्त्राः मध्यमपुरुषेण आख्यातस्य संयुक्ताः भवन्ति ते प्रत्यक्षकृताः इत्युच्यन्ते। तथा च मन्त्राः त्वमिन्द्रबलादधि वि न इन्द्र मृधो जहि किञ्च कुत्रचन स्तोतारः प्रत्यक्षतः कथ्यन्ते। स्तोतव्यानि च वस्तूनि परोक्षतः कथ्यन्ते यथा मा चिन्तयत् मा चिदन्यत् विशंसत कण्वा अभिप्रगायत उपप्रेत कुशिकाश्चेतयध्वम् इति। आध्यात्मिक्याः मन्त्राः आध्यात्मिक्याः ऋचस्ताः भवन्ति यासु उत्तमपुरुषस्य प्रयोगो भवति किञ्च
तासु ऋक्षु अहमिति सर्वनाम्नः प्रयोगो भवति। यथा लवसूक्तस्य इन्द्रो वैकुण्ठः इत्यादिकाः मन्त्राः। एतेषां मन्त्राणां वक्ता इन्द्रः स्वयमेव अस्ति। यथा वा वागाम्भ्रणीयसूक्तस्य अहं रुद्रेभिर्वसुभिश्चराम्यहम् आदित्यैरुत विश्वदेवैः अहं मित्रा वरुणोभा विभर्म्यहम् इन्द्राग्नि अहम् अश्विनोभा अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा पर एना पृथिव्यै तावती महिना सम्बभूव। तत्र परोक्षकृताः प्रत्यक्षकृताः च मन्त्राः भूयिष्ठाः सन्ति। आध्यात्मिकाश्च मन्त्राः अल्पाः एव सन्ति। तेषु मन्त्रेषु स्तुतिरेव भवति, न आशीः। आशीर्वचनं न भवति। यथा इन्द्रस्य नु वीर्याणि प्रवोजम् इत्यस्मिन् सूक्ते क्वचित् तु आशीः एव समुपलभ्यन्ते, न तु स्तुतिः। यथा सुचक्षा अहमक्षिभ्यां भूयासं सुवर्चामुखेन सुश्रुतकर्णाभ्यां भूयासम् इति। एवम् अद्य गायत्री, उष्णिक्, अनुष्टुप्, बृहति, पङ्क्ति, त्रिष्टुप्, जगती छन्दसां परिचयम् अकरोत्। पुनः निरुक्ते षड्भावविकाराः, देवतास्वरूपविचारः, ऋचां त्रैविध्यं च अपठत्। धन्यवादः।